नमस्सर्वेभ्यः अस्माकं न्यायवर्गे भवतां सर्वेषां स्वागतम्। दीपिकाग्रन्थे पदार्थान् विभजते द्रव्येति पदस्य अर्थः पदार्थः इति व्युत्पत्त्या अभिधेयत्वं पदार्थसामान्यलक्षणम् इति लभ्यते। ननु अत्र विभागात् एव सप्तत्वे लब्धे सप्तग्रहणं किमर्थम् इति चेत् न अधिकसंख्याव्यवच्छेदार्थत्वात्। ननु अतिरिक्तपदार्थः प्रमितः न वा नाद्यः प्रमितस्य निषेधायोगात् नान्त्यः प्रतियोगी प्रमितिं विना निषेध अनुपपत्तेः इति चेत् न पदार्थत्वं द्रव्यादि सप्त अन्यतमत्वं व्याप्यम् इति विवच्छेदार्थत्वात्। ननु सप्त अन्यतमत्वं सप्त भिन्नभिन्नत्वम् एवं च सप्तभिन्नस्य अप्रसिद्धतया सप्त अन्यतमत्वं कथम् इति चेत् न द्रव्यादि सप्त अन्यतम अभावात् सप्त अन्यतमत्वं द्रव्यादिभेदसप्तकाभाववत्वात् इति तदर्थत्वात् एवम् अग्रेपि द्रष्टव्यम्। ओके, प्रश्नः कः भगिनी? अस्मिन् परिच्छेदे नास्ति, पूर्वस्मिन् परिच्छेदे यत् भवत्या पठितं तत्र सुखबोधिनी तत्र किमस्ति इत्युक्ते ननु बहुषु पूर्वपक्षस्य प्रश्नः अस्ति किल, ननु बहुषु ग्रन्थेषु कुत्र अस्ति, तत्र चतुर्थं ननु बहुषु तर्कग्रन्थेषु सत्सु किमर्थम् अपूर्वग्रन्थः, अपूर्वः इत्युक्ते तत्र अर्थः कः? पूर्वं नास्ति वा किमस्ति? नूतनं वा? अपूर्वः इत्युक्ते नूतनग्रन्थः किमर्थं रचितः एवं वा? अस्तु अस्तु। इत्युक्ते एतादृश बहवः ग्रन्थाः सन्ति खलु, तर्हि तस्मात् बालानां बोधः भवतु किमर्थं नूतनग्रन्थः रचितः ग्रन्थकारेण इति प्रश्नः। तदर्थं वदति अत्र बालानां सुखबोधाय अत्र अन्ये ये ग्रन्थाः सन्ति तेषाम् अतिविस्तृतत्वात् बालानां सुखबोधः न भवति इति कृत्वा नूतनग्रन्थः रचितः येन बालानां सुखबोधः भवेत्। तत्तु अवगतम्। अस्तु, अपूर्वः इति किम् अस्ति अर्थः? अस्तु, समीचीनम्, अवगतम्, श्रुतवती, सम्यक् अस्ति। ओके, तर्हि इदानीं ओके, अत्र उक्तं पदार्थान् विभजते इति। इदानीं तत्र मूलवाक्ये द्रव्यगुणकर्मसामान्यविषये समवाय अभावः सप्तपदार्थाः इति उक्तमासीत्। तत्र सामान्यतया तत्र शास्त्रग्रन्थेषु कथम् उच्यते इति चेत् तत्र सामान्यलक्षणम् उक्त्वा तदनन्तरमेव विशेषस्य बोधः भवति। अत्र पदार्थानां विभागः इति विशेषवार्ता। तत्र सामान्यं नाम किम् इति एव न एतावता उक्तं, पदार्थः नाम कः इति एतावता न उक्तं। तर्हि तदनुक्त्वा पदार्थान् विभजते इति किमर्थम् एतादृशं करोति इति चेत् अत्र द्रव्यगुणकर्मसामान्यविशेषसमवाय अभावः सप्तपदार्थाः, पदार्थाः इत्यस्य पदस्य अर्थः पदार्थः इति व्युत्पत्तिः वर्तते। तर्हि तेन एव सामान्यस्य बोधः अस्ति। पदार्थः इत्युक्ते पदस्य अर्थः इति सामान्यबोधः अस्ति इति कृत्वा तदनुक्त्वा साक्षात् विभागं प्रदर्शयति। तर्हि पदार्थः इत्युक्ते पदस्य अर्थः इति व्युत्पत्त्या तत्र पदार्थः, तत्र पदार्थः इति शब्दस्य अभिधेयत्वम् इति अर्थः, अभिधेयत्वम् इति अर्थः। तर्हि तत्र अर्थशब्दस्य पदार्थः इत्यत्र पदस्य अर्थः, अर्थशब्दस्य अर्थः अस्ति अभिधेयः। अभिधा नाम अभिधेयः नाम अभिधायाः विषयः, अभिधायाः विषयः। अभिधा नाम सङ्केतः, सङ्केतः। इदानीम् अहं घटः इति अहं वदामि चेत् तत्र घटः इत्यनेन कस्य सङ्केतः इति चेत् तत्र कम्बुग्रीवादिमान् इति यः पदार्थः यः मम पुरतः वर्तते विषयः, तदेव तत्र अभिधेयः इत्युक्ते अभिधायाः विषयः। अभिधायाः विषयः मम पुरतः कश्चन घटः। तर्हि अत्र यत् पदम् अस्ति तद्द्वारा अर्थस्य बोधः भवति, अर्थस्य सङ्केतः भवति, तदेव अभिधेयः। इत्युक्ते अस्मिन् जगति
अस्मिन् जगति यानि यानि वस्तूनि सन्ति तत् तेषां सर्वेषां पदद्वारा सङ्केतः अवश्यं भवति, तेषां सर्वेषां नाम वर्तते। अस्मिन् जगति यानि वस्तूनि सन्ति तेषां सर्वेषाम् अभिधेयत्वं वर्तते। अतः पदार्थत्वं नाम अभिधेयत्वं, यद्वयं ज्ञातुं योग्यः, यस्य नामकरणम् अस्ति, यस्य नाम अस्ति, यस्य पदद्वारा सङ्केतः अस्ति। पटः इति वयं वदामः चेत् पटद्वारा सङ्केतः अस्ति, तत्र वस्त्रविशेषस्य सङ्केतः वर्तते। तर्हि अभिधेयत्वं पदार्थसामान्यलक्षणम् इति लभ्यते। तदनन्तरम् इदानीं पूर्वपक्षे पृच्छति, ननु अत्र विभागादेव सप्तत्वे लब्धे सप्तग्रहणं किमर्थम् इति चेत् न। पूर्वपक्षी पृच्छति, तत्र विभागः प्रदर्शितः अस्ति, द्रव्यगुणकर्मसामान्यविशेषसमवायः इति समवायाभावः इति उक्तं। तर्हि तेन एव अवगन्तुं शक्यते सप्तपदार्थाः सन्ति इति, सप्त सन्ति इति वयं जानीमः। तर्हि पुनः किमर्थं सप्त इति किमर्थं वक्तव्यं? सप्त इति वदनस्य आवश्यकता नास्ति खलु। तर्हि अत्र किं वक्तव्यम् इति चेत् अत्र विभागः इति शब्दस्य अर्थः, अत्र पदार्थान् विभजते इत्यत्र विभागः इति पदस्य अर्थः अत्र केवलं विभागः इति नास्ति। अत्र विभागः इत्युक्ते गुणः इति नास्ति, परन्तु विभागः इत्युक्ते अवान्तरधर्मः इत्युक्ते व्याप्यधर्मः। तर्हि अत्र विभागः इत्युक्ते व्याप्यधर्मः इत्युक्ते तत्र द्रव्ये द्रव्यत्वं, गुणे गुणत्वं, कर्मणि कर्मत्वम् इति एवं रीत्या व्याप्यधर्मः एव विभागः इति अर्थः। तर्हि तत्र मूलग्रन्थे द्रव्यगुणकर्मसामान्य इत्यादिकं यत् मूलग्रन्थे उक्तं, तत्र द्रव्यगुणकर्म इत्यादयः पदार्थाः सन्ति, तेषां पदार्थत्वम् इति तत्र व्याप्यं वर्तते। इत्युक्ते द्रव्यत्वं, गुणत्वं, कर्मत्वम् इति प्रत्येकं धर्मस्य बोधः भवति इति विभागपदेन तदेव बोधः इति धर्मस्य बोधः अस्ति। पदार्थत्वं द्रव्यादि सप्त अन्यतमत्वं व्याप्यम् इति व्यवच्छेदार्थम् इति अग्रे उक्तमस्ति। तस्मात् पूर्वम् अत्र उक्तम् अधिकसङ्ख्याव्यवच्छेदार्थत्वात्। तर्हि अत्र ग्रन्थे किमर्थं सप्तग्रहणम् इति चेत् संख्या मास्तु, न्यूनसङ्ख्या अपि मास्तु, स्पष्टतया सप्त एव इति वक्तुम् इच्छामः, तदर्थं तत्र सप्त इति उक्तम् अधिकसङ्ख्यायाः निवारणार्थम्। तर्हि इदानीम् अत्र पूर्वपक्षी पृच्छति, अस्तु अधिकसङ्ख्यायाः निवारणम् इति वदति चेत् तर्हि अष्टमपदार्थः अस्ति इति जानाति वा न वा? अष्टमपदार्थः ज्ञातः वा न वा? तर्हि यदि ज्ञातः, अष्टमपदार्थः ज्ञातः, तर्हि तस्य निषेधः कथं शक्यते? तर्हि सप्तग्रहणं कथम्? अष्टमपदार्थः अस्ति इति जानाति चेत् तर्हि तत्र अष्टमपदार्थः नास्ति इति न वक्तुं शक्यते खलु, निषेधः न शक्यते। यदि अष्टमपदार्थः अस्ति इति एव न जानाति तर्हि निषेधः किमर्थं? तर्हि सप्तग्रहणं किमर्थं? सप्तग्रहणं सः वदति अधिकसङ्ख्यायाः व्यवच्छेदार्थत्वात् इति वदति। तर्हि अधिकसङ्ख्या अष्टमपदार्थः ज्ञातः वा न वा? अष्टमपदार्थः ज्ञातः चेत् तर्हि निषेधः न शक्यते। अष्टमपदार्थः न ज्ञातः चेदपि निषेधः न शक्यते। यतोहि यावत्पर्यन्तं घटः अस्ति इति न जानामि तावत्पर्यन्तं घटः नास्ति इति न वक्तुं शक्नोमि। इत्युक्ते घटः इति कश्चन तत्र किञ्चित् वस्तु अस्ति इति यावत्पर्यन्तं न जानामि, प्रतियोगिनः ज्ञानं यावत्पर्यन्तं नास्ति तावत्पर्यन्तं तत्र अभावस्य ज्ञानं न भवितुम् अर्हति। अत्र अष्टमपदार्थः अस्ति इति जानाति चेत् तदानीं तत्र निषेधः इति वक्तुं शक्यते। यदस्ति तस्य निषेधः शक्यते। इदानीम् अष्टमपदार्थः एव नास्ति चेत् कथं तत्र निषेधः शक्यते? तर्हि किमर्थं तत्र सप्तग्रहणम् इति इदानीमपि प्रश्नः अवशिष्यते। तर्हि सिद्धान्ती वदति तत्र पदार्थत्वं द्रव्यादि सप्त अन्यतमत्वव्याप्यम् इति सः वदति। तर्हि तत्र व्यवच्छेदः इति शब्दस्य ज्ञातव्यम् इति अर्थः। तर्हि अत्र किम् उक्तम् इति चेत् पदार्थत्वं द्रव्यादि सप्त अन्यतमत्वम् इति उक्तं। तर्हि अत्र किम् अस्ति इति चेत् तत्र यत्र यत्र पदार्थत्वं तत्र तत्र द्रव्यादि सप्त अन्यतमत्वं, पदार्थत्वं व्याप्यं, द्रव्यादि सप्त अन्यतमत्वं व्यापकम् इति बोधनार्थम् अत्र सप्तग्रहणम् इति उक्तं। तर्हि इदानीं पूर्वपक्षी पृच्छति सप्त अन्यतमत्वम् इत्युक्ते सामान्यतया कः अर्थः इत्युक्ते सप्त भिन्नभिन्नत्वम्
इत्युक्ते सप्त अन्यतमत्वं नाम अष्टमपदार्थः अस्ति इति अर्थः। अष्टमपदार्थः अस्ति तर्हि सप्त अन्यतमत्वं नाम सप्त विहाय अन्यत् किमपि अस्ति इति पूर्वपक्षी पृच्छति। तर्हि सिद्धान्ती वदति एवं नास्ति, अष्टमपदार्थः नास्ति, सप्तभिन्नस्य अप्रसिद्धतया तर्हि कथं सप्त अन्यतमत्वम्? इदानीम् एतावता उक्तं यत् केवलं सप्तपदार्थाः एव सन्ति, अष्टमपदार्थः नास्ति। तर्हि अष्टमपदार्थः एव नास्ति, अष्टमपदार्थः प्रसिद्धः नास्ति, तर्हि किमर्थं भवान् वदति यद् पदार्थत्वं द्रव्यादि सप्त अन्यतमत्वव्याप्यम्? अन्यतमत्वम् इति किमर्थं वदति भवान्? इदानीम् अष्टमपदार्थः एव नास्ति, प्रसिद्धः नास्ति चेत् सप्तम अन्यतमत्वं, सप्त अन्यतमत्वं नाम सप्त भिन्नभिन्नत्वं, तर्हि तथा नास्ति खलु, तर्हि किमर्थं सप्त अन्यतमत्वम् इति वदति इति पृच्छति। तर्हि इदानीं सिद्धान्ती वदति द्रव्यादि सप्त अन्यतमत्वं नाम द्रव्यादिभेदसप्तकाभाववत्वम् इति सः वदति। वस्तुतः द्रव्यादि सप्त अन्यतमत्वं व्याप्यम् इति उक्तं, तर्हि सप्त अन्यतमत्वम् इत्युक्ते भिन्नत्वम् इति नास्ति, इत्युक्ते अष्टमपदार्थः अस्ति इति नास्ति। तर्हि किमर्थं सप्त अन्यतमत्वम् इति उक्तम् इति चेत् अत्र द्रव्यं गुणः न, गुणः द्रव्यं न, कर्म गुणः न इति एवं रीत्या अन्ततो गत्वा तत्र षड् भेदाः सन्ति। अत्र सप्तपदार्थाः सन्ति, अभावं विहाय अत्र षड् भावपदार्थाः सन्ति, तत्र षड् भेदाः सन्ति। तर्हि अत्र द्रव्यादिभेदसप्तक अभाववत्वम् इत्युक्ते तत्र सप्त अभावः, केवलं षड्भेदाः एव सन्ति, सप्तमभेदः नास्ति। द्रव्यादिभेदसप्तक अभाववत्वं बोधयितुम् अत्र सप्त अन्यतमत्वम् इति उक्तम् इति एतादृशबोधः भवतु इति कृत्वा सप्तग्रहणम् इति अत्र सिद्धान्ती वदति। तर्हि अत्र द्रव्यगुणकर्मसामान्यविशेषसमवाय इति षड् भावपदार्थाः सन्ति। तर्हि द्रव्यं गुणः न इति एकः भेदः, गुणः द्रव्यं न इति अन्यः भेदः इति एवं रीत्या तत्र षड् भेदाः सन्ति, षड्भेदाः सन्ति। तर्हि षड् भेदाः एव सन्ति, सप्तभेदाः न सन्ति इति एतादृशबोधनार्थं सप्त अन्यतमत्वम् इत्युक्ते एतेषु द्रव्येषु तत्र किञ्चित् द्रव्यम् इति बोधनार्थम् एतेषु द्रव्येषु सर्वेषु द्रव्येषु पदार्थत्वम् इति धर्मः वर्तते इति एतादृशव्याप्तिबोधनार्थं तत्र सप्तग्रहणं कृतम् इति नैयायिकानां मतम्। अत्र भगिनी केचन विषयाः तत्र विभागः इत्युक्ते किम् उक्तवती? विभागः इत्युक्ते तत्र व्याप्यः इति उक्तवती किल? तत्र इत्युक्ते कस्य बोधः भवति तत्र? ननु अत्र विभागादेव सप्तत्वे लब्धे सप्तग्रहणं किमर्थम् इति चेत् न, विभागात् एव इत्युक्ते पृथक्तया नाम उल्लेखः तदेव विभागः अस्ति वा इति तत्र पूर्वक्षी पृच्छति। विभागः इत्युक्ते द्रव्यगुण यदि तत्र सप्त न वदति तर्हि द्रव्यगुणकर्मसामान्यविशेषसमवाय अभावाः पदार्थाः इति वदति चेत् तत्र प्रत्येकं स्वीकृत्य वयं गणनां कुर्मः चेत् सप्त इति लभ्यते। सत्यम्। अतः सप्तग्रहणं किमर्थं कृतम् इति पृच्छति। तत्तु अवगतम्। अत्र पदार्थत्वं द्रव्यादि सप्त अन्यतमत्वं व्याप्तमिति व्यवच्छेदात्तत्वात् इति एतत् वाक्यं सम्यक् न बुध्यते भगिनी, एकवारं वदति वा? इत्युक्ते इदानीं सः वदति सप्तग्रहणं किमर्थम् इति। इदानीं सिद्धान्ती वदति तत्र सप्तग्रहणं किमर्थम् इति चेत् अत्र पदार्थत्वम् इति यः धर्मः, एतेषु ये पदार्थाः सन्ति तेषु सर्वेषु पदार्थेषु तत्र समानः धर्मः कः इति चेत् पदार्थत्वम् इति धर्मः। यत्र यत्र पदार्थत्वं भवति तत्र तत्र द्रव्यादि सप्त अन्यतमत्वं भवति इति वदति। एतेषु द्रव्येषु सर्वेषु पदार्थत्वम् इति धर्मः वर्तते, यत्र यत्र पदार्थत्वं तत्र तत्र द्रव्यादि सप्त अन्यतमत्वम् इति वर्तते। सप्त अन्यतमत्वम् इति व्यापकं, तर्हि पदार्थत्वम् इति समानः धर्मः सर्वत्र वर्तते इति बोधनार्थं तत्र सप्तग्रहणं कृतम्।
अपि च तत्र व्यवच्छेदार्थत्वात् इत्युक्ते किमपि उक्तवती न ज्ञानमिति अस्ति वा व्यवच्छेदः व्यवच्छेदः इत्युक्ते व्याप्तम् इति ज्ञातव्यम् इति ज्ञातव्यार्थं ज्ञानार्थं। ज्ञानार्थम् अस्तु अस्तु भगिनि अवगतवती तदेव किञ्चित् ईषद्भ्रमः आसीत् अस्तु ओके तर्हि इदानीं दीपिका दृष्टा तर्हि इदानीं किञ्चित् न्यायबोधनीं प्रति वा भगिनि एतदपि दीपिका एव अस्ति मया किं दृष्टं न्यायबोधनी कुत्र मया न प्रेषितम् या इट्स् क्षणं भगिनि न्यायबोधनी कुत्र अस्ति मया प्रेषितं खलु भवत्याः कृते आं प्रेषितवती अहं न स्टोर् कृतवती परन्तु पश्यामि एकनिमिषं पश्यामि भगिनि यदि वाट्सप् मध्ये अस्ति लिङ्क् प्रेषयामि प्राप्तम् एकक्षणं डौन्लोड् कृतवती अतः लिङ्क् मम पार्श्वे अस्तु पश्यामि एकक्षणम् क्षम्यतां भगिनि तत्र ओके प्राप्तं मम स्क्रीन् दृश्यते वा आम् आं दृश्यते भगिनि दृश्यते एतत् किमर्थम् एतत्तु नास्ति भगिनि एकनिमिषम् अहं पश्यामि प्रेषयामि प्रेषितवती मया ओ मया प्रेषितं खलु भवत्याः कृते न प्रेषितं वा प्रेषितं भगिनि एकवारम् अहं डौन्लोड् कृतवती तत् पुस्तकम् एकवारं तत् लिङ्क् पश्य क्षम्यतां भगिनि तत्र पश्यन्ती अस्मि एकनिमिषम् भगिनि क्षम्यतां भगिनि अत्र ओके पश्यामि आगतं वा न वा इति आगतं क्षम्यताम् आगतं दृश्यते वा न अधुना तु लोड् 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 एतत् पुस्तकं डौन्लोड् कृतवती अतः लिङ्क् मम पार्श्वे नास्ति अस्तु पश्यन्ति अस्ति एतदेव अस्ति सत्यम् ओके ओके न्यायबोधनीयं कथमस्ति इति चेत् अतः पदार्थान् विभजते द्रव्येति तत्र सप्तग्रहणं पदार्थत्वं द्रव्यादिसप्त अन्यतमत्वव्याप्यम् इति व्याप्तिलाभाय ननु शक्तिपदार्थस्य अष्टमस्य सत्त्वात् कथं सप्तैव इति तथा हि वह्निसंयुक्ते इन्धनादौ सत्यपि मणिसंयोगे दाहः न जायते तच्छून्येन तु जायते अतः समवधाने शक्तिर्नश्यति मन्यभावदशायां दाहानुकूला शक्ति उत्पद्यते इति कल्प्यते तस्मात् शक्तिः अतिरिक्तः पदार्थः इति चेत् न मणेः प्रतिबन्धकत्वेन मण्यभावस्य कारणत्वेनैव निर्वाहे मणिसमवधान असमवधानाभ्याम् अनन्तशक्ति अशक्ति तत्प्रागभावकल्पनायाः अन्यायत्वात् तस्मात् सप्तैव इति सिद्धम् तर्हि इदानीम् अत्र व्याप्तिलाभस्य विषये तु तत्र दीपिकायां यथा उक्तं तथैव अत्रापि पदार्थत्वं
पदार्थान् विभजते तत्र सप्तग्रहणं पदार्थत्वं द्रव्यादि सप्त अन्यतमत्वं व्याप्यम् इति तत् सर्वं समानम् इदानीम् अत्र नूतनविषयः अस्ति अत्र मीमांसकाः वदन्ति शक्तिः इति अन्यः पदार्थः अपि अस्ति अष्टमः पदार्थः अस्ति इति मीमांसकाः वदन्ति तर्हि तस्य निराकरणम् अत्र क्रियमाणम् अस्ति तर्हि अत्र पूर्वपक्षी मीमांसकाः पृच्छन्ति शक्तिपदार्थस्य अष्टमस्य सत्त्वात् कथं सप्तैव इति वदति अष्टमपदार्थः अस्ति खलु तर्हि किमर्थं सप्तैव इति वदति तर्हि तत्र वदति तर्हि यदा तत्र वह्निसंयोगे इन्धनं यदस्ति फ्यूयल् यदस्ति वह्निना यदा संयुक्तं भवति तदानीं तत्र शक्तिः दाहशक्तिः उत्पद्यते वह्नौ इदानीं तत्र चन्द्रकान्तमणिः इति कश्चन मणिः वर्तते तर्हि वह्नेः पुरतः चन्द्रकान्तमणिः स्थाप्यते चेत् इत्युक्ते तत्र एकः चन्द्रकान्तमणिः इति वर्तते यदा अग्निसमीपे तं मणिं वयं स्थापयामः तदानीं अग्नौ या शक्तिः विद्यते दाह अनुकूलशक्तिः सा शक्तिः नश्यति मणिं स्थापयामः चेत् चन्द्रकान्तमणिं स्थापयामः चेत् तर्हि चन्द्रकान्तमणिः वस्तुतः प्रतिबन्धकभूतः वर्तते तेन दाहः न भवति तर्हि यदा मणेः अभावः भवति तदानीं दाहः जायते तर्हि तेन वयं किं कुर्मः इति चेत् तेन अग्नौ दाह अनुकूलशक्तिः अनुमीयते अग्नौ दाह अनुकूलशक्तिः वर्तते इति कथम् अनुमीयते इति चेत् तत्र मणिः स्थाप्यते चेत् दहनं न भवति मणेः अभावे दहनं भवति इति कृत्वा अग्नौ शक्तिः वर्तते दाह अनुकूलशक्तिः वर्तते अस्तु अस्तु तर्हि मणौ च दाहस्य विनाशकारिणी शक्तिः वर्तते इति अपि अनुभूयते इति चन्द्रकान्तमणिः अन्य एकः मणिः वर्तते सूर्यकान्तमणिः सः मणिः चन्द्रकान्तमणेः अपि प्रतिबन्धकः भवति यथा अग्नौ दाहकारिणी शक्तिः अस्ति किन्तु चन्द्रकान्तमणिः यदा समीपे वर्तते तदानीं दाहकारिणी शक्तिः या वर्तते तस्य नाशः भवति तथैव तत्रैव यदा सूर्यकान्तमणिः आनीयते तदानीं पुनः चन्द्रकान्तमणेः शक्तेः नाशः भवति अर्थात् अग्नौ दाहशक्तिः आयाति दाहकारिणी शक्तिः आयाति अग्निः इदानीं दाहं करोति तर्हि अग्निः अस्ति अग्नौ दाहकारिणी शक्तिः वर्तते चन्द्रकान्तमणिः वर्तते चेत् दाहकारिणी शक्तिः नश्यति पुनः सूर्यकान्तमणिः तत्रैव आनीयते चेत् चन्द्रकान्तमणौ या शक्तिः सा नश्यति इति कृत्वा अग्नेः दाहकारिणी शक्तिः जायते इति कृत्वा अष्टमः पदार्थः शक्तिः इति कश्चन पदार्थः अस्ति इति मीमांसकानां मतं तदेव तत्र उक्तमस्ति तथा हि वह्निसंयुक्ते इन्धनादौ सत्यपि मणिसंयोगे दाहः न जायते मणिसंयोगे इत्युक्ते चन्द्रकान्तमणिसंयोगे दाहः न जायते तत् शून्येन तादृशमणिः नास्ति चेत् दाहः जायते अतः मणिसमवादाने शक्तिः नश्यति मणिसंयोगेन शक्तिः नश्यति तस्य अभावदशायां दाहानुकूलशक्तिः उत्पद्यते इति कल्प्यते मणिः अस्ति चेत् शक्तिः नास्ति शक्तिः नश्यति मणेः अभावे दाहानुकूलशक्तिः उत्पद्यते इति अनुमीयते इति कल्प्यते तस्मात् शक्तिः अतिरिक्तः पदार्थः इति चेत् न इदानीं तत्र सिद्धान्ते वदति तथा नास्ति पूर्वपक्षी वदति शक्तिः अतिरिक्तपदार्थः अस्ति एवमस्ति शक्तिः अतिरिक्तपदार्थः अस्ति इति सिद्धान्ते वदति न तथा नास्ति मणेः प्रतिबन्धकत्वेन मणेऽभावस्य कारणत्वेन निर्वाहे मणिः चन्द्रकान्तमणिः प्रतिबन्धकत्वेन वर्तते मणेः अभावेन दाहः जायते इति निर्वाहे एतादृशं शक्तिः इति अतिरिक्तपदार्थं वयं स्वीकुर्मः चेत् अव्यवस्था भवति इत्युक्ते एवं रीत्या वक्तव्यं मणिः अस्ति चेत् शक्तिः नश्यति मणि अभावे शक्तिः जायते पुनः मणिः आनीयते चेत् नश्यते पुनः मणिः तत्र निष्कासितः चेत् शक्तिः जायते इति एवं रीत्या शक्तेः ध्वंसः शक्तेः उत्पत्तिः इति पुनः पुनः एवं रीत्या वयं वदामः चेत् अव्यवस्था भवति
अतः शक्तिः इति पृथक् पदार्थः मास्तु। तादृशशक्तिः तु तेजसि एव वर्तते, तादृशतेजसः तु पदार्थः एव अस्ति खलु। तस्मात् सप्त एव इति वयं वदामः चेत् तत्र एव लाघवं। तर्हि किमर्थं पुनः शक्तिः इति वक्तव्यं? शक्तिः इति वदामः चेत् अव्यवस्था भवति। तर्हि शक्तिमतोः तत्र अभेदः इति स्वीकुर्मः। तेन किम् अस्ति इति चेत् शक्तिमतः या तेजः वर्तते तत्तु पदार्थः अस्ति, कश्चित् पदार्थः अस्ति, तेन एव निर्वाहः शक्यते। तर्हि किमर्थं तत्र शक्तेः ग्रहणं पृथक्तया करणीयं? शक्तेः ग्रहणं कुर्मः चेत् अव्यवस्था एव भवति। तत्र मणिः अस्ति चेत् शक्तिः नश्यति, पुनः मणेः अभावे शक्तिः जायते, तदनन्तरं पुनः मणिः भिन्नमणिः आनीयते चेत् तत्र शक्तिः जायते, निवारितः चेत् एवं रीत्या पुनः पुनः वयं वदामः चेत् तत्र क्लेशः, तत्र गौरवम् अस्ति इति कृत्वा तथा मास्तु। तदपेक्षया तेजः इति पदार्थः तु मया स्वीकृतः अस्ति, तत् पर्याप्तमस्ति इति नैयायिकानां मतम्। अस्तु अस्तु, अवगतम् भगिनि, रोमाञ्चकः अस्ति। तर्हि अत्र एव स्थगनं कुर्मः अद्य। अतः तत्र शक्तेः स्वीकारः नास्ति इति एव अन्ततो गत्वा, परन्तु तत्र दीपिकायां नास्ति किल, शक्तिविषयः नास्ति दीपिकायाम्। अस्तु अस्तु, सम्यक् अस्ति। नो चेत् इतोपि तत्र इतोपि किञ्चित् तत्र फोटो पश्यामः। एकक्षणं, तत्र दीपिकायां किञ्चित् पश्यामः, तत् दृष्ट्वा स्थापयामः। एकक्षणं, तत्र पुनः अन्यत्र गन्तव्यम्। PDF फैल् मध्ये सेव् करोतु तत्र। किं लिङ्क् कुत्र सेव् करणीयम्? अत्र लिङ्क्स् add bookmark. You can do that. Which one you are using? You are using Edge. Are you using Edge? I am using the iPad. Oh, you're using the iPad. Okay, you can save the link and bookmark it so that it will go to the same book whenever you want to. Yeah. So this we did this. So now agre tatah agre tatra dravyani prithvyap tejo vayavakashakala दिगात्ममनांसि नवैव द्रव्यं विभजते तत्रेति तत्र द्रव्यादिमध्ये द्रव्याणि नवैव इति अन्वयः कानि तानि इत्यतः आह पृथ्वी इति ननु तमसः दशमद्रव्यस्य विद्यमानत्वात् कथं नवैव द्रव्याणि इति। सो इदानीम् अत्र मूलग्रन्थे तत्र द्रव्याणि पृथ्व्यप् तेजो वायवाकाशकालदिगात्ममनांसि नवैव इति एवं रीत्या उक्तमस्ति। नवद्रव्याणि सन्ति इति उक्तमस्ति। तर्हि इदानीं द्रव्यस्य विभजनं क्रियते। तत्र इति किमर्थम् उक्तम् इति चेत् तत्र इत्युक्ते द्रव्यादिमध्ये द्रव्याणि नव सन्ति इत्यर्थः। कानि तानि इति अत्र उच्यते। पृथ्व्यप् तेजो वायवाकाशकालदिगात्मा मनांसि इति तत्र उक्तम्। इदानीं पूर्वपक्षः पृच्छति, इदानीं पुनः आक्षेपः, किमर्थं नव एव इति वदति? तत्र दशमः द्रव्यमपि अस्ति खलु, तमः इति दशमः द्रव्यम् अस्ति। ननु तमसः दशमद्रव्यस्य विद्यमानत्वात् कथं नवैव इति द्रव्याणि इति सः पूर्वपक्षी पृच्छति। तदानीं तथा हि नीलं तमश्चलति इति अबाधितप्रतीतिबलात् नीलरूप आधारतया क्रियाधारतया च तमसः द्रव्यत्वं तावत् सिद्धं। तत्र तमसः न आकाशादिपञ्चके अन्तर्भावः रूपवत्वात् अत एव न वायौ स्पर्शाभावात् सदागतिमत्वाभावाच्च नापि तेजसि भास्वररूपाभावात् उष्णस्पर्शाभावाच्च नापि जले शीतस्पर्शाभावात् नीलरूपवत्वाच्च नापि पृथ्व्यां गन्धाभावात् स्पर्शरहितत्वाच्च तस्मात् तमः दशमद्रव्यम् इति चेत् न। तमसः तेजोभावरूपत्वात् तथा हि तमः न रूपी द्रव्यम् आलोकसहकृत चक्षुर्ग्राह्यत्वात् आलोकाभाववत् रूपीद्रव्य चाक्षुष प्रमायाम् आलोकस्य कारणत्वात् तस्मात् प्रौढप्रकाशक तेजः सामान्याभावः तमः। तत्र नीलं तमश्चलति इति प्रतीतिः भ्रमः, अतः नवद्रव्याणि इति सिद्धम्।
ओके तर्हि इदानीं पूर्वपक्षे पृच्छति यद् दशमद्रव्यम् अपि अस्ति खलु किमर्थं नव एव इति वदति दशमद्रव्यम् अस्ति खलु तर्हि तमः इति दशमद्रव्यम् अस्ति खलु इति तमः इत्युक्ते तत्र शाडो इति रात्रौ यदा भवति खलु अन्धकारे तर्हि तत्र इदानीं तत्र यदा तमः यद् तमः वर्तते तत्र तमः चलति इति प्रतीतिः अस्ति यदा वयं गच्छामः तदानीं तमः अपि अस्माकं पृष्ठतः गच्छति खलु अतः तमसि क्रिया वर्तते इति अस्ति अपि च तमः नीलरूपे वर्तते तर्हि एतादृशप्रतीतिः अस्ति नीलं तमः चलति इति अबाधितप्रतीतिबलात् नीलरूपेण वर्तते रूपं तु केवलं द्रव्येषु एव भवति रूपं वर्तते तमसि इति कृत्वा तमः अपि द्रव्यं भवेत् अपि च तत्र द्रव्यस्य लक्षणं किम् अस्ति द्रव्यम् इत्युक्ते क्रियावत्वात् अथवा रूपवत्वात् द्रव्यं गुणवत्वात् रूपवत्वात् अथवा क्रियावत्वात् तत्र द्रव्यं तर्हि तमसि नीलरूपमपि अस्ति अपि च चलनक्रिया अपि वर्तते इति कृत्वा तमः द्रव्यं भवतु तमः दशमद्रव्यं भवतु इति पूर्वपक्षी पृच्छति तदानीं सिद्धान्ते वदति तमः तत्र कुत्र अन्तर्भवितुम् अर्हति द्रव्यम् अस्ति चेत् आकाशे अन्तर्भवितुम् अर्हति वा इति चेत् आकाशे न भवितुम् अर्हति यतोहि तमसि रूपं वर्तते आकाशे तु रूपं नास्ति अथवा वायौ भवितुम् अर्हति वा इति चेत् तत्र वायौ न भवितुम् अर्हति यतोहि तमसि स्पर्शाभावः अस्ति स्पर्शः नास्ति अपि च वायुः सदा गतिमत्वम् अस्ति तमसि सदा गतिमत्वं नास्ति तेजसि भवितुमर्हति वा इति चेत् तेजसि तु भास्वररूपं भवति तमसि भास्वररूपं नास्ति तेजसि उष्णस्पर्शः भवति तमसि उष्णस्पर्शः नास्ति अतः तेजसि अपि न भवितुमर्हति जले भवितुमर्हति वा इति चेत् जले अपि न भवितुमर्हति यतोहि तत्र जले शीतस्पर्शः भवति तर्हि तमसि शीतस्पर्शः नास्ति तमसि तु नीलरूपं वर्तते जले तु नीलरूपं नास्ति अभास्वररूपं वर्तते अभास्वरशुक्लरूपं वर्तते तर्हि पृथिव्यां भवितुमर्हति वा इति चेत् पृथ्व्यामपि न भवितुमर्हति यतोहि पृथिव्यां गन्धवत्वं वर्तते तमसि तु गन्धवत्वं नास्ति स्पर्शरहितत्वम् अपि अस्ति तमसि पृथिव्यां तु स्पर्शत्वमपि अस्ति इति कृत्वा अत्र यानि द्रव्याणि सन्ति तेषु तमसः अन्तर्भावः न शक्यते अतः इदानीं तत्र पूर्वपक्षी एव वदति एतद् इत्युक्ते यानि द्रव्याणि उक्तानि तेषु तमसः अन्तर्भावः न शक्यते इति कृत्वा दशमद्रव्यं भवतु इति सः वदति तदानीं सिद्धान्ति वदति न तथा नास्ति तमः इत्युक्ते किम् इति चेत् तेजोभावः यत्र तेजः नास्ति तत्र तस्य अभावः एव तमः तेजोभावरूपत्वात् तमः वस्तुतः तेजसः अभावः एव अस्ति तत्र तेजः अस्ति तत्र द्रव्येषु अभावः इति अपि पदार्थः अस्ति तेजाभावः इति अपि तत्र एव आयाति तर्हि किमर्थं पुनः तमः इति दशमद्रव्यं तथा मास्तु न आवश्यकम् तथा हि इतोपि अग्रे वदति तथा हि तमः न रूपी द्रव्यम् आलोकसहकृतचक्षुग्राह्यत्वात् इत्युक्ते यस्य द्रव्यस्य प्रत्यक्षं कथं जायते द्रव्यस्य प्रत्यक्षं जायते यतोहि तत्र प्रकाशः अस्ति आलोकः अस्ति आलोकः तत्र रूपमपि अस्ति द्रव्येषु रूपम् अस्ति आलोकः अपि अस्ति प्रकाशः अस्ति चेत् तदानीं चक्षुग्राह्यत्वं भवति तत्र तमः इत्यत्र तु आलोक अभावः अस्ति खलु तमः इत्यत्र आलोकः अभावः अस्ति तर्हि तत्र रूपीद्रव्यस्य चाक्षुषा प्रत्यक्षं भवति यतोहि तत्र रूपम् अस्ति अपि च आलोकः अपि अस्ति रूपीद्रव्यचाक्षुषप्रमायाम् आलोकस्य कारणं तत्र रूपीद्रव्यस्य प्रत्यक्षार्थम् आलोकः कारणं तमः इत्यस्य प्रत्यक्षार्थं तत्र तमः इत्यत्र तु आलोकः एव नास्ति अतः यदि तमः द्रव्यम् इति चेत् तत्र रूपम् अस्ति तर्हि रूपम् अस्ति आलोकः अस्ति चेत् प्रत्यक्षं भवेत् परन्तु तत्र आलोकः एव नास्ति कथं तत्र द्रव्यम् इति वदति तस्मात् प्रौढप्रकाशतेजः सामान्याभावः तमः अतः अत्र एतादृशनिर्वाहः सम्यक् अस्ति प्रौढप्रकाशः यः अस्ति तेजः तस्य अभावः सामान्याभावः एव तमः
तर्हि तत्र नीलं चलति तत्र नीलं तमश्चलति इति प्रतीतिः अस्ति खलु इति चेत् तादृशप्रतीतिः भ्रमवशात् अस्ति वस्तुतः वास्तविक यथार्थप्रतीतिः नास्ति भ्रमः अस्ति अतः नवद्रव्याणि एव इति सिद्धं दशमद्रव्यं नास्ति इति सः वदति अस्तु अन्तिमवाक्ये तत्र नीलं तमश्चलति इति प्रत्ययः भ्रमः परन्तु एतावता तु सम्यक् अस्ति तस्मात् प्रौढप्रकाशतेजः सामान्यभावस्तमः आलोकः यदि भवति तस्मात् तमसः अस्तित्वमेव नास्ति इति भवती उक्तवती तत्तु सत्यं परन्तु नीलस्तमश्चलति इति तु प्रत्ययभ्रमः कथं तत्तु ज्ञायते किल अस्माकं दृष्टि आगच्छति किल भ्रमवशात् एव आगच्छति वस्तुतः तमसि नीलरूपं नास्ति यदि रूपमस्ति चेत् तत्र आलोकद्वारा तत्र प्रत्यक्षं भवेत् तत्र आलोकः एव नास्ति तर्हि कथं प्रत्यक्षमेव न भवेत् आलोकः अस्ति चेदेव द्रव्यस्य प्रत्यक्षं भवति अत्र आलोकः एव नास्ति तर्हि कथं प्रत्यक्षं नीलरूपम् इति कथं प्रत्यक्षं जायते तत्र प्रत्यक्षं न भवितुम् अर्हति यतोहि आलोकः नास्ति अतः नीलरूपम् इति यद्वयं वदामः तत्तु भ्रमवशात् वदामः चलनम् इति क्रिया वयं वदामः तदपि भ्रमवशात् वस्तुतः चलनं तु तमसि नास्ति वस्तुतः तत्र यदा वयं गच्छामः तदानीं गमनम् अस्माकम् अस्ति अस्माकं गमनं तत्र तमसि वर्तते इति भाति अस्तु समीचीनं अवगतम् अधुना तु अवगतम् अस्ति भगिनी एकवारम् एतदपि प्रेषयतु न एतत् यत् दर्शयन्ती अस्ति अधुना एतद् वा ओके ओके दीपिका इति सर्च् करोति चेत् इंटर्नेट् मध्ये लभ्यते अहं प्रेषयामि अस्तु प्रिण्ट् सम्यक् अस्ति तस्मिन् पुस्तके ईषत् प्रिण्ट् सम्यक् नास्ति अतः तत्र प्रेषयामि अस्तु अत्र स्थगनं कुर्मः भगिनि अस्तु धन्यवादः भगिनि धन्यवादः नमस्कारः रेकार्डिङ्ग् स्थगनं करोमि एकक्षणम्